रत्नैः कल्पितमानसं हिमजलैः स्नानं च दिव्याम्बरम्। नानारत्नविभूषितं मृगमदां मोदाङ्कितं चन्दनम्। जाजी चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तदा। दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसम्। भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम्। शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम्। ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम्। वीणाभेरि मृदङ्गकाहलकला गीतं च नृत्यं तथा। साष्टाङ्गप्रणतिस्तुतिर्बहुविधा एतत् समस्तं मया। सङ्कल्पेन समर्पितं तव विभो पूजा गृहाण प्रभो। आत्मा त्वं गिरिजापतिः सहचरा प्राणः शरीरं गृहम्। पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः। सञ्चारः पदयो प्रदक्षिणविधिस्तोत्रादि सर्वा गिरो। यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। शम्भो तवाराधनम्। शम्भो तवाराधनम्। करचरणकृतं वा कायकर्मजं वा श्रवणनयनजं वा मानसं वा पराधं। विहितमविहितं वा सर्वमेतत्क्षमस्व शिव शिव करुणाब्धे श्रीमहादेव शम्भो।